ओम शनिश्चराय नमः। आज आप भगवान शनि महाराज का शनिश्चर स्तवराज स्तोत्र श्रवण करने वाले हैं। भगवान शनि की कृपा पाने के लिए यह स्तोत्र विशेष माना जाता है। जिनकी कुंडली में दोष होता है, शनि की दशा चलती रहती है, कार्यों में रुकावट पैदा होती है, शत्रु प्रबल होते हैं और शत्रु बार बार घात पहुंचाने का प्रयास करते हैं, जीवन संकटों से घिरा हुआ रहता है और हर तरह से नकारात्मक ऊर्जा घेरे हुए रहती है। ऐसे व्यक्तियों को शनि स्तवराज का पाठ करना चाहिए, श्रवण करना चाहिए। खासकर शनिवार के दिन आप चाहें तो नित्य प्रतिदिन इस स्तोत्र का पाठ और श्रवण कर सकते हैं। ऐसा करने से भगवान शनिदेव की कृपा प्राप्त होती है और कहा जाता है जिसके ऊपर शनि महाराज की कृपा हो जाए वह रंक से राजा बन जाता है। चलिए सुनते हैं दिव्य शनि स्तवराज, जो कि हमने लगातार श्रवण के लिए उपलब्ध कराया है। भगवान शनि महाराज का ध्यान करिए और इस स्तोत्र को श्रवण करिए। आपके जीवन से समस्त प्रकार के कष्ट, विघ्न, विपत्ति, संकट, रोग बाधा, ग्रह बाधा दूर हो जाएगी। सुनते रहिए। ओम अस्य श्री शनिश्चर स्तवराजस्य सिंधुदीप ऋषि गायत्री छन्दः आपो देवता शनिश्चर पीत्यर्थं पाठे विनियोगः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरा शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायाशुतोऽवतु कोटराक्षोदृशौ पातु शिखिकण्ठनिभाश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तका पातु भुजौ मे भयदोऽवतु सौरिरमे हृदयं पातु नाभिं शनैश्च वरोऽवतु गृहराजः कटिं पातु शर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौर्यैर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावली मुखा दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः गृहराजः कराली च शूरपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देवपतिर्बाहुः वृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सूर्यात्मभूः विष्णोर्हरो गणपतिः कुमारः कामईश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलांगो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरभिनन्दनः ग्रहप्रीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्य
दैत्यनन्दन सतभिद्रुक्ष दयिता त्रयोदशि तिथि प्रियः तिथात्मा तिथिगणो नक्षत्र गणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समीपुष्प प्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जन चयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छाया सुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यते ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यास्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते शौरे तदा तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लौह्य प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरायस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वराहकामं शनिश्चान्तर्दधे तदा इति श्रीभविष्यपुराणे शनिश्चरस्तव राजः सम्पूर्णः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। अस्य श्री शनिश्चरस्तवराजस्य सिन्धुदीप ऋषिः गायत्री छन्दः आपो देवता शनिश्चर प्रीत्यर्थं पाठे विनियोगः नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायाश्रुतोऽवतु कोटराक्षोदृशौ पातु शिखिकण्ठनिभाश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तका पातु भुजौ मे भयदोऽवतु सौरिरमे हृदयं पातु नाभिं शनैश्च वरोऽवतु गृहराजः कटिं पातु शर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौर्यैर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो इलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावली मुखा दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः गृहराजः कराली च शूरपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देवपतिर्बाहुः वृतान्तो न
नैऋतस्तथा शशिमरुत्कुबेरश्च ईशानः सूर्यात्मभूः विष्णोर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरभिनन्दनः ग्रहप्रीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रुक्षदयिता त्रयोदशि तिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जन चयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छाया सुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यते ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यास्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते शौरे तदा तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लौह्य प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वरः कामं शनिश्चान्तर्दधे तदा इति श्रीभविष्यपुराणे शनिश्चरस्तव राजः सम्पूर्णः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। अस्य श्री शनिश्चरस्तवराजस्य सिन्धुदीप ऋषिः गायत्री छन्दः आपो देवता शनिश्चरपीत्यर्थं पाठे विनियोगः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरः शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायाश्रुतो वतु कोटराक्षोदृशौ पातु शिखिकण्ठनिभाश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तका पातु भुजौ मे भयदोऽवतु सौरिरमे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु शर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौर्यैर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो
नीलोत्पल निभासनि शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठ निभो इलाश्छाया हृदय नन्दनः कालदृष्टिकोटराक्षः स्थूल रोमावली मुखा दीर्घो निर्मांस गात्रस्तु शुष्को घोरो भयानकः नीलांशु क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः गृहराजः कराली च शूरपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देव पतिर्बाहुः वृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सूर्यात्मभूः विष्णोर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरभिनन्दनः ग्रहप्रीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रुक्षदयिता त्रयोदशि तिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जन चयच्छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छाया सुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यते ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यास्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते शौरे तदा तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लौह्य प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वराकामं शनिश्चान्तर्दधे तदा इति श्रीभविष्यपुराणे शनिश्चरस्तव राजः सम्पूर्णः ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ शं शनिश्चराय नमः ॐ अस्य श्री शनिश्चरस्तवराजस्य सिन्धुदीप ऋषिः गायत्री छन्दः आपो देवता शनिश्चर पीत्यर्थं पाठे विनियोग
योगः नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरासनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायाश्रुतोऽवतु कोटराक्षोदृशौ पातु शिखिकण्ठनिभाश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तका पातु भुजौ मे भयदोऽवतु सौरिरमे हृदयं पातु नाभिं शनैश्च वरोऽवतु गृहराजः कटिं पातु शर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठेन्नित्यं शौर्यैर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिः कोटराक्षः स्थूलरोमावली मुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः गृहराजः कराली च शूरपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिकासुतः केतुर्देवपतिर्बाहुः हृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सूर्यात्मभूः विष्णोर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टो रुष्टः कामरूपः कामदोरभिनन्दनः ग्रहप्रीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रुक्षदयिता त्रयोदशि तिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जन च यच्छभिः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छाया सुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यते ध्रुवं कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यास्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते शौरे तदा तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लौह्य प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्यते
मुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वराकामं शनिश्चान्तर्दधे तदा इति श्रीभविष्यपुराणे शनिश्चरस्तवराजः सम्पूर्णः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। अस्य श्री शनिश्चरस्तवराजस्य सिन्धुदीप ऋषिः गायत्री छन्दः आपो देवता शनिश्चरपीत्यर्थं पाठे विनियोगः। नारद उवाच ध्यात्वा गणपतिं राजा धर्मराजो युधिष्ठिरः धीरा शनैश्चरस्येमं चकारस्तवमुत्तमं शिरो मे भास्करिः पातु भालं छायाशुतोऽवतु कोटराक्षोदृशौ पातु शिखिकण्ठनिभाश्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तका पातु भुजौ मे भयदोऽवतु सौरिर मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु शर्वतोरभिनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्षामेतां पठे नित्यं शौर्यैर्नाम बलैर्युतां सुखी पुत्री चिरायुश्च स भवेन्नात्र संशयः शौरिः शनैश्चरः कृष्णो नीलोत्पलनिभः शनिः शुष्कोदरो विशालाक्षो दुर्निरीक्षो विभीषणः शिखिकण्ठनिभो नीलश्छाया हृदयनन्दनः कालदृष्टिकोटराक्षः स्थूलरोमावली मुखः दीर्घो निर्मांसगात्रस्तु शुष्को घोरो भयानकः नीलांशुः क्रोधनो रौद्रो दीर्घश्मश्रुजटाधरः मन्दो मन्दगतिः खञ्जो तृप्तः संवर्तको यमः गृहराजः कराली च शूरपुत्रो रविः शशि कुजो बुधो गुरुः काव्यो भानुजः सिंहिका सुतः केतुर्देवपतिर्बाहुः हृतान्तो नैऋतस्तथा शशि मरुत्कुबेरश्च ईशानः सूर्यात्मभूः विष्णोर्हरो गणपतिः कुमारः कामैश्वरः कर्ता हर्ता पालयिता राज्येशो राज्यदायकः छायासुतः श्यामलाङ्गो धनहर्ता धनप्रदः क्रूरकर्म विधाता च सर्वकर्मावरोधकः तुष्टोरुष्टः कामरूपः कामदोरभिनन्दनः ग्रहप्रीडाहरः शान्तो नक्षत्रेषु ग्रहेश्वरः स्थिरासनः स्थिरगतिर्महाकायो महाबलः महाप्रभो महाकालः कालात्मा कालकालकः आदित्यभयदाता च मृत्युरादित्यनन्दनः शतभिद्रुक्षदयिता त्रयोदशि तिथिप्रियः तिथात्मा तिथिगणो नक्षत्रगणनायकः योगराशिर्मुहूर्तात्मा कर्ता दिनपतिः प्रभुः समीपुष्पप्रियः श्यामस्त्रैलोक्यभयदायकः नीलवासा क्रिया सिन्धुर्नीलाञ्जन चयच्छ
छविः सर्वरोगहरो देवः सिद्धो देवगणस्तुतः अष्टोत्तरशतं नाम्नां सौरेच्छाया सुतस्य यः पठेन्नित्यं तस्य पीडा समस्ता नश्यते ध्रुवम् कृत्वा पूजां पठेन्मर्त्यो भक्तिमान्यास्तवं सदा विशेषतः शनिदिने पीडा तस्य विनश्यति जन्मलग्ने स्थितिर्वापि गोचरे क्रूरराशिगे दशासु च गते शौरे तदा तवमिमं पठेत् पूजयेद्यः शनिं भक्त्या समीपुष्पाक्षताम्बरैः विधाय लौहे प्रतिमां नरो दुःखाद् विमुच्यते बाधायान्यग्रहाणां च यः पठेत् तस्य नश्यति भीतो भयाद् विमुच्येत बद्धो मुच्येत बन्धनात् रोगी रोगाद् विमुच्येत नरायस्तवमिमं पठेत् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः स्तवं निशम्य पार्थस्य प्रत्यक्षो भूच्छनैश्चरः दत्त्वा राज्ञे वराकामं शनिश्चान्तर्दधे तदा इति श्रीभविष्यपुराणे शनिश्चरस्तव राजः सम्पूर्णः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः। ॐ शं शनिश्चराय नमः।